सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वपुरुषाणः अश्वपूर्वां रतमद्यामस्तनादिप्रमोदिनीं श्रियं देवीमो वे श्रीर्मा देवी सुषदां तां स्वस्मितां हिरण्यप्राकारं मात्रां ज्वलन्तीं तरपतां तरपयन्ते पद्मे स्थितां पद्मवर्णां तामिहोमुपवे श्रियं चन्द्राप्रभासां यजसां ज्वलन्तीं श्रीं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यन्तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदविल्लवा तस्याफलानि तपसा नुदन्तो मायान्तरायास्य माध्या अलक्ष्मी उपेतमां देवसखा कीर्तिष्ठापणिना सह प्रातभूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमीर्तिं ददातु मे चुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं सुमृद्धिं च सर्वानिर्णुद्विग्रहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीशने ईश्वरिक्कुं सर्वभूतानां तामिहोमुपवे श्रियं मनसः काममा कोतिं वाचा सत्यमसेमहे पशूनां रूपमन्नस्य मयि श्रीः यसा कर्तमेन प्रजा भूता मयि सम्भवकर्तमा श्रियं वासाय मे कुले मातरं पद्ममालिनी आपाश्रितं तु सिक्थाने चिक्ले तामसविग्रहे देवे मातरं श्रियं वासाय मे कुले आध्यां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आध्यां यः करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दुष्वान् विन्देयं पुरुषाणः या सूर्यप्रियतो भूता जहुज्जाता च मन्नुः श्रियं पञ्चदर्शं च श्रीकामा सततं जपेत् आनन्दः कृतमश्चैवाचिक्लीता इव विश्रुता ऋगयस्ते त्रिः पुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्म ऊरू पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं ददाम्यहम् अश्वदायी च गौदायी धनदायी महाधने धनं मे च सुदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रं धनं धान्यं हस्तास्त्वादिकवीरतम् प्रजानां भवसे माता आयुष्मन्तं करोतु मां चन्द्राभ्यां लक्ष्मीं ईशानां सूर्याभ्यां श्रियमेश्वरीं चन्द्रां सूर्य अग्निवर्णाभ्यां श्रीमहालक्ष्मीमुपास्महे धनर्मग्निर्धनं वायुर्धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वरुणा धनमनुस्सुते वेदतेयं पिबं सोमा पिबतो वित्रः सोमं धनस्य सोमेनो मय्यां ददातु सोमिना न क्रोधो न मरजस्य न लोभो नाशुभामते भवतीं कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा वर्षन्तु विभावनी देवो अभ्रस्य विद्युता रोगान्तो सर्वे च स ब्रह्मादिशो जहे पद्मप्रिये पद्मे पद्महस्ते पद्माल्ये पद्मदलायताक्षे विष्णुपूरे विष्णो मनो अनुकूले त्वं पद्मामयि सन्दिष्ट्वा